स्वामी समर्थ, जय जय स्वामी समर्थ, ओम नमः शिवाय. नमस्कार मंडळी, मी प्रदीप कुलकर्णी. वटसावित्री पौर्णिमेच्या आपल्या सर्वांना मनपूर्वक शुभेच्छा. आज आपल्याला सौभाग्यदायक शिवमंत्राचं सकाळी संध्याकाळी पठण करायचं आहे. वडाच्या झाडामध्ये शिवतत्व सामावलेलं असतं आणि म्हणूनच या दिवशी वडाचं पूजन महत्त्वाचं आहे. सोबत या मंत्राचं पठण श्रवण अवश्य करा. त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्वशिवार्पणं. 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 त्रिदलं त्रिगुणाकारं। त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं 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 त्रिनेत्रं च त्रिधायुक्तं। त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं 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 त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं। त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारं एकबिल्व शिवार्पणं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। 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 त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं। त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं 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 त्रिजन्मं पापसंहारं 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 एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं। त्रिजन्मं पापसंहारम् एकबिल्वशिवार्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुक्तं त्रिजन्मं पापसंहारम्।